नारायणस्तोत्रम् नारायणो यो नरभुजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसा तमादिनारायण देवमीरे पुराणवर्णः पुरुषोत्तमस्य पुराणमत्र पुरुषः पुराण दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमत्र पुरुषः पुराण दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे मन्त्रामुखो मन्त्रगुणैः सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवोऽखिलमन्त्रगम्य तस्मादिनारायण देवमीडे निःश्वासभूतनिगमालिरस्य प्रश्वासरूपागमपङ्क्तिरिद्धा समस्तशस्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे निःश्वासभूतनिगमालिरस्य प्रश्वासरूपागमपङ्क्तिरिद्धा समस्तशस्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णं मनोराजमेकं समश्रितसंसृतिपारमेति विधिर्विधानं न हित्र किंचित् तमादिनारायण देवमीडे यो वासुदेव खलु वामदेवो यो देवदेव प्रथमं ततो पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे यो वासुदेव खलु वामदेवो यो देवदेव प्रथमं ततो पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये स्वतमादिनारायण देवमीडे शेषतः क्लेशनिवृत्तये स्वतमादिनारायण देवमीडे गुरुर्गुरूणां ऋषभो ऋषीणां यो देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति इति श्रीशाण्डिल्यसंहितायां पञ्चमे भक्तिखण्डे एकादशोऽध्याये नारायणस्तोत्रम् सम्पूर्णम्।